ॐ नमः सिद्धेभ्यः, ॐ नमः सिद्धेभ्यः, ॐ नमः सिद्धेभ्यः। श्री वीतरागाय नमः। ॐ नमस्ते भगवते श्रीमती पांचतीर्थंकराय द्वादश कल्पमिश्रिताय शुक्ल ध्यानाय पवित्राय सर्वज्ञाय स्वयंभूमि सिद्धाय बद्धाय परमात्माय परम सुखाय त्रिलोकमयी व्याप्ताय अनंत संसार चित परिमर्दनाय अनंत दर्शनाय अनंत वीराय अनंत ज्ञानाय अनंत सुखाय सिद्धाय बद्धाय त्रिलोक वंशिकाय सत्य ज्ञानाय सत्य ब्राह्मणे ध्यान फणामंडल मंडिताय ऋषि कारिका शावक अभोगा प्रमुख चतुर संगोपसर्ग विनाशनाय घाती कर्मनाशनाय अघाती कर्मनाशनाय अबादम अस्माकम श्रेष्ठी समान नरेंद्र कुमार जी, आदेश जी, अमित जी, पारुल जी, यथार्थ जी, पीहू जी, समस्त जैन परिवार फिरोजाबाद निवासना सा परिवार श्रेष्ठ श्रीमान गौरव जी, रजनी जी, मेरू जी, समस्त परिवार संस्थान अवयदान संयुक्त परिवार श्रेष्ठ श्रीमान अशोक कुमार जी, मीना जी, आगरा निवासना सा परिवार श्रेष्ठ श्रीमान रविकांत जी, मंजू जी एवं समस्त संस्थान अवयदान संयुक्त परिवार से एवं समस्त ज्ञानदाराम गुरुकुल के छात्र छात्रा सा परिवार से एवं समस्त औषधि मरीज के शीघ्र स्वास्थ्य लाभ हेतु एवं आरोग्यार्थम च एवं अरिष्ट निवारणार्थम व्याधिं धनन्तु व्याधिं धनन्तु व्याधिं धनन्तु मृत्यं छिन्नछिन्नने रति कामं रति कामं क्रोधं पापं धैर्यं शौर्यं सर्वग्निभ्यं सर्वायुभ्यं शत्रुभ्यं सर्वोत्सर्गं सपरमन्त्रं सशूलरोगं सक्षयरोगं सकुष्ठरोगं सकृमिरोगं सनरमार्यं सगजमार्यं सअश्वमार्यं सगोमार्यं समहिषमार्यं सधन्यमार्यं सवृक्षमार्यं सगुलमार्यं सपत्तमार्यं सपुष्पमार्यं सफलमार्यं सराष्ट्रमार्यं सदेशमार्यं सविष्णुयानि सविता शाक्री डाक्री मयानि सवेदनीयं समोहनीयं सकर्माष्टकम। ओम सुदर्शन महाराज मम चक्रक्रम सत्य तेजो बल शौर्य वीर शांति कुरु कुरु सब जीवानंदनम सब जनानंदनम सब दिव्यानंदनम सब गोकुलानंदनम सब ग्रामानंदनम सब कर्वटानंदनम सब मट्टानंदनम सब पत्तानंदनम सब द्रोणमुखानंदनम सब शंभानंदनम सब योगानंदनम सब यजमानंदनम सर्वं दुःखं हनदय दय पच पच कोट कोट शीघ्रं शीघ्रं यत् सुखं तेन लोकेषु व्याधिर्वर्षिणमर्जिताम् आरोग्यं स्वस्तिरस्तु विधेयते। श्री शांतिरस्तु। कुल धन्य दान सदासु चंद्रप्रभु बांसफूल मल्ली वर्धमान पुष्पदंत शीतल मुनिशुभय नेमिनाथ पार्श्वनाथ इत्यभ्यो नमः। यते मंत्रं नवानां शांति आर्तगंधोदक धारा वैष्णव। श्री शांतिरस्तु, शिवमस्तु, जगमारोग्यमस्तु, पुष्टिरस्तु, समृद्धिरस्तु, कल्याणमस्तु, अभिवृद्धिरस्तु, कुल भक्त धन्यदान सदास्तु श्री सद्धर्म बल आरोग्य ऐश्वर्य वृद्धिरस्तु। ओम नमो अड़मो संपूर्ण कल्याण।